शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे सप्तमोऽध्यायः। श्रीशुक उवाच एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतः बुधः प्रीणयन् इव भारत्या विदुरः प्रति अभाषत। विदुर उवाच ब्रह्मन् कथं भगवतः चिन्मात्रस्य अविकारिणः लीलया च अपि युज्येरन् निर्गुणस्य गुणाः क्रियाः। क्रीडायाम् उद्यमः अर्भस्य कामः चिक्रीडिश अन्यतः स्वतः तृप्तस्य च कथं निवृत्तस्य सदा अन्यतः। अस्राक्षीद् भगवान् विश्वं गुणमय्या आत्ममायया तया संस्थापयति एतद् भूयः प्रति अपिधास्यति। देशतः कालतः यः असौ अवस्थातः स्वतः अन्यतः अविलुप्त अवबोधात्मा स युज्येत अजया कथं। भगवान् एक एव एष सर्वक्षेत्रेषु अवस्थितः अमुष्य दुर्भगत्वं वा क्लेशः वा कर्मभिः कुतः। एतस्मिन् मे मनो विद्वन् खिद्यते अज्ञानसङ्कटे तन्नः पराणुद विभो कश्मलं मानसं महत्। श्रीशुक उवाच स इत्थं चोदितः क्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवत् चित्तः स्मयन् इव गतस्मयः। मैत्रेय उवाच सेयं भगवतः माया यद् नयेन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यम् उत बन्धनं। यद् अर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टुः स्वशिरः छेदनादिकः। यथा जले चन्द्रमसः कम्पादिः तत्कृतो गुणः दृश्यते असन् अपि द्रष्टुः आत्मनः अनात्मनः
गुणः स वै निवृत्तिधर्मेण वासुदेव अनुकम्पया भगवत् भक्तियोगेन तिरोधत्ते शनैः इह यद् इन्द्रिय उपरामः अथ द्रष्टृ आत्मनि परे हरौ विलीयन्ते तदा क्लेशाः संसुप्तस्य इव कृत्स्नशः अशेष संक्लेश शमं विधत्ते गुण अनुवाद श्रवणं मुरारेः कुतः पुनः तद् चरणारविन्द पराग सेवारितः आत्मलब्धा विदुरौवाच सञ्छिन्नः संशयः मह्यं तव सूक्त असिना विभो उभयत्र अपि भगवन् मनो मे सम्प्रधावति साधु एतद् व्याहृतं विद्वन् आत्ममाया अयनं हरेः आभाति अपार्थं निर्मूलं विश्वमूलं न यद् बहिः यः च मूढतमः लोके यः च बुद्धेः परं गतः तौ उभौ सुखम् एधेते क्लिश्यति अन्तरितः जनः अर्थ अभावं विनिश्चित्य प्रतीतस्य अपि न आत्मनः तां चापि युष्मद् चरण सेवया अहं पराणुदे यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयः व्यसनार्दनः दुरापाहि अल्पतपसः सेवा वैकुण्ठवर्त्मसु यत्र उपगीयते नित्यं देवदेवः जनार्दनः सृष्ट्वा अग्रे महद् आदीनि सविकारणि अनुक्रमात् तेभ्यः विराजम् उद्धृत्य तमनु प्राविशद् विभुः यमाहुः आद्यं पुरुषं सहस्र अङ्घ्रि उरुबाहुकम् यत्र विश्व इमे लोकाः सविकासं समासते यस्मिन् दशविधः प्राणः स इन्द्रिय अर्थ इन्द्रियः त्रिवृत् त्वया ईरितः यतः वर्णाः तद् विभूतिः वदस्व नः यत्र पुत्रैः च पौत्रैः च नप्तृभिः सह गोत्रजैः प्रजा विचित्र आकृतय आसन् याभिः इदं ततं प्रजापतीनां स पतिः चक्लिपे कान् प्रजापतीन् सर्गान् च एव अनुसर्गांश्च मनून् मन्वन्तराधिपान् एतेषाम् अपि वंशान् च वंश अनुचरितानि च उपर्यधश्च ये लोका भूमेः मित्र आत्मज आसते तेषां संस्थां प्रमाणं च भूः लोकस्य च वर्णय तिर्यं मानुष देवानां सरीसृप पतत्रिणां वदनः सर्ग संव्यूहं गार्भ स्वेद द्विज उद्भिदां गुण अवतारैः विश्वस्य सर्ग स्थिति अप्यय आश्रयं सृजतः श्रीनिवासस्य व्याचक्ष्व उदारविक्रमं
वर्ण आश्रम विभागान् च रूपशील स्वभावतः ऋषीणां जन्म कर्मादि वेदस्य च विकर्षणं यज्ञस्य च वितानानि योगस्य च पथः प्रभो नैष्कर्म्यस्य च सांख्यस्य तन्त्रं वा भगवत् स्मृतं पाखण्डपथवैषम्यं प्रतिलोम निवेशनं जीवस्य गतयः याः च यावतीः गुणकर्मजाः धर्म अर्थ काम मोक्षाणां निमित्तानि अविरोधतः वार्ताया दण्डनीतेः च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रह नक्षत्र ताराणां कालावयव संस्थितिं दानस्य तपसः वापि यत् च इष्टापूर्तयः फलं प्रवासस्थस्य यो धर्मः यश्च पुंस उतापदि येन वा भगवान् तुष्येद् धर्मयोनिः जनार्दनः सम्प्रसीदति वा येषाम् एतद् आख्याहि च अनघ अनुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तमा अनापृष्ठम् अपि ब्रूयुः गुरवः दीनवत्सलाः तत्त्वानां भगवन् तेषां कतिधा प्रतिसङ्क्रमः तत्र इमं क उपासीरन् क उ स्विद् अनुशेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत् तद् गुरु शिष्य प्रयोजनं निमित्तानि च तस्य इह प्रोक्तानि अनघ सूरिभिः स्वतः ज्ञानं कुतः पुंसां भक्तिः वैराग्यम् एव वा एतान् मे पृच्छतः प्रश्नान् हरेः कर्म विवित्सया ब्रूहि मे अज्ञस्य मित्रत्वाद् अजया नष्टचक्षुषः सर्वे वेदाः च यज्ञाः च तपः दानानि च अनघ जीव अभयप्रदानस्य न कुर्वीरन् कलाम् अपि श्रीशुक उवाच स इत्थम् आपृष्ठ पुराणकल्पः कुरु प्रधानेन मुनिप्रधानः प्रवृद्धहर्षः भगवत्कथायां सञ्चोदितः तं प्रहसन् इव आह इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीमद्भागवते तृतीयस्कन्धे सप्तमोऽध्यायः। श्रीशुक उवाच एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुधः प्रीणयन्निव भारत्या विदुरः प्रत्यभाषत। विदुर उवाच ब्रह्मन् कथं भगवतश्चिन्मात्रस्या विकारिणः
लीलया चापि युज्येरन्निर्गुणस्य गुणाक्रियाः क्रीडायामुद्यमोर्भस्य कामश्चिक्रीडिषाण्यतः स्वतस्तृप्तस्य च कथं निवृत्तस्य सदान्यतः अस्राक्षीद्भगवान् विश्वं गुणमय्या आत्ममायया तया संस्थापयत्यैतद्भूयः प्रत्यपि धास्यति देशतः कालतो योऽसौ अवस्थातः स्वतोऽन्यतः अविलुप्तावबोधात्मा स युज्येताजया कथम् भगवानेक एवैष सर्वक्षेत्रेष्वस्थितः अमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिः कुतः एतस्मिन्मे मनो विद्वन् खिद्यते ज्ञानसङ्कटे तन्नः पराणुदविभो कश्मलं मानसं महत् श्रीशुक उवाच स इत्थं चोदितः क्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तः स्मयन्निव गतस्मयः मैत्रेय उवाच सेयं भगवतो माया येन येन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनं यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टुः स्वशिरश्छेदनादिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः दृश्यते सन्नपि द्रष्टुः आत्मनोऽनात्मनो गुणः स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह यदेन्द्रियोपरामोऽथ द्रष्ट्रात्मनि परे हरौ विलीयन्ते तदा क्लेशाः संसुप्तस्येव कृत्स्नशः अशेषसङ्क्लेशशमं विधत्ते गुणानुवादश्रवणं मुरारेः कुतः पुनस्तच्चरणारविन्दपरागसेवारितरात्मलब्धा विदुर उवाच सञ्छिन्नः संशयो मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन्मनो मे सम्प्रधावति साध्वेतद्व्याहृतं विद्वन् आत्ममायायनं हरेः आभात्यपार्थं निर्मूलं विश्वमूलं न यद्बहिः यश्च मूढतमो लोके यश्च बुद्धेः परं गतः तावुभौ सुखमेधेते क्लिश्यत्यन्तरितो जनः अर्थाभावं विनिश्चित्य प्रतीतस्यापि नात्मनः तां चापि युष्मच्चरणसेवयाहं पराणुदे यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयोर्व्यसनार्दनः दुरापाह्यल्पतपसः सेवा वैकुण्ठवर्त्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्राङ्घ्र्युर्बाहुकं यत्र विश्व इमे लोकाः सविकासं समासते
यस्मिन् दशविधः प्राणः सेन्द्रियार्थेन्द्रियस्त्रिवृत् त्वयेरितो यतो वर्णास्तद्विभूतिर्वदस्वनः यत्र पुत्रैश्च पौत्रैश्च नप्तृभिः सह गोत्रजैः प्रजा विचित्राकृतय आसन्याभिरिदं ततं प्रजापतीनां सपतिः चक्लृपेकान् प्रजापतीन् सर्गांश्चैवानुसर्गांश्च मनून्मन्वन्तराधिपान् एतेषामपि वंशांश्च वंशानुचरितानि च उपर्यधश्च ये लोका भूमेर्मित्रात्मजासते तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णय तिर्यङ्मानुषदेवानां सरीसृपपतत्रिणां वदनः सर्गसंव्यूहं गार्भस्वेदद्विजोद्भिदां गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययाश्रयं सृजतः श्रीनिवासस्य व्याचक्ष्वोदारविक्रमं वर्णाश्रमविभागांश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्मादि वेदस्य च विकर्षणं यज्ञस्य च वितानानि योगस्य च पथः प्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत्स्मृतं पाखण्डपथवैषम्यं प्रतिलोमनिवेशनं जीवस्य गतयो याश्च यावतीर्गुणकर्मजाः धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिं दानस्य तपसो वापि यच्चेष्टापूर्तयोः फलं प्रवासस्थस्य यो धर्मो यश्च पुंस उतापदि येन वा भगवान् स्तुष्येद्धर्मयोनिर्जनार्दनः सम्प्रसीदति वा येषाम् एतदाख्याहि चानघ अनुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तमा अनापृष्टमपि ब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कतिधा प्रतिसङ्क्रमः तत्रेमं क उपासीरन् कवु स्विदनुशेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद्गुरु शिष्यप्रयोजनं निमित्तानि च तस्येह प्रोक्तान्यनघसूरिभिः स्वतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा एतान्मे पृच्छतः प्रश्नान् हरे कर्मविवित्सया ब्रूहि मे ज्ञस्य मित्रत्वादजया नष्टचक्षुषः सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानघ जीवाभयप्रदानस्य न कुर्वीरन् कलामपि श्रीशुक उवाच स इत्थमापृष्टपुराणकल्पः कुरु प्रधानेन मुनिप्रधानः प्रवृद्धहर्षो भगवत्कथायां चोदितस्तं प्रहसन्निवाह
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।